नमो नमः। लक्ष्मी तथा सरस्वती एतयोः विषये अहं किमपि वक्तुकाम। परीक्षायां पृष्टः प्रश्नः निम्नलिखितांशस्य भावं स्पष्टीकुर्वन्तु इति। वित्तकोषे अनेककोटिरूप्यकाणां चौर्यम् अभवत्, परन्तु एका बहुमूल्या लेखनी तत्र एव आसीत्। कश्चन चतुरः बालकः लिखितवान्, लक्ष्म्याः चौर्यं सम्भवेत् परन्तु सरस्वत्याः चौर्यं न साध्यम् इति। अपर अंशः, गति एतस्य कृते शरणम् एतस्य आवश्यकता अस्ति, एवमेव प्रगतिः एतस्य कृते आचरणम् एतस्य आवश्यकता अस्ति।